समानम् सप्तरश्मिन् गृणीषेणोऽनमग्निम् पित्रोरुपस्थे षत्तमस्य चरतो ध्रुवस्य विश्वादिवो रोचनापप्रिवांसम् उक्षामहाभिवक्षये अजरस्थस्थापितवोदर्विश्वः उर्व्याः पदो निदधाति सानो रिहन्त्यूधो अरुषासो अस्य समानम् वत्समपि सञ्चरन्ति विश्वग्धेनो विचारतः सुमेके अनपवृज्याम् अध्वनोमिमाने विश्वान् केताम् अधिमहो दधाने धीरासः पदम् कवयो नयन्ति नानाहृदा रक्षमाणा दुर्गम् शिशासन्तः पर्यपश्यन्त सिन्धो माविरेभ्यो अभवत् सूर्यो नृक्षेण्यः परिकाष्ठा सुजेन्ययीरेण्यो महो अर्भाय जीवसे पुरुत्रागदभवत्सूरहेभ्यो गर्भेभ्यो मघवा विश्वदर्शतः तथा ते अग्ने सुजयम् राजोर्ददासुर्वाजेभिरासुषाणाः उभे यत्तोकेतनजेतथा नारदस्सहान् ऋणयन्त देवाः बोधा मे अस्य वचसोजविष्ठमम् निष्ठस्य प्रभृतस्य स्वधावः ईयदित्वो अनुत्वो गृणादि वन्दारुस्ते धर्मम् वन्दे अग्ने ये वायवो मामते यन्ते अग्ने पश्यन्तो अन्धम् दूरिरादरक्षणम् रक्षतान् सुकृतो विश्ववेदादित्सम् दयद्रिपभो नागदेभुः यो नो अग्ने अररिवाङ्गायुररातीवा वर्तयति द्वयेन मन्त्रो गुरुः पुनरस्तुसो अस्मानो विशिष्टधर्मम् दुरुक्तैः उत वायः सहस्य प्रविद्वान् मर्तो मर्तम् वर्तयति द्वयेन अतपायस्तवमानस्तु बन्तमग्ने वाकिम् नोदुरिराय धायीः मधीर्यम् विष्टो मादरिस्वाहोतारम् विश्वाप्सुम् विश्वदेव्यम् नियन्तधर्मनुष्यासभिक्षस्वा अर्णचित्रम् वपुषे विभावम् ददानविन्नदभन्तवन्माग्निर्वरो सम्मतस्य चाकन् युषन्त विश्वान्यस्य कर्मोपस्तुतिम् भरमानस्य कारोः नित्ये जिन्युयम् सदने जगृभ्रे प्रशस्तिभिर्दधिरे यज्ञयासः प्रसूनायन्त गृभयन्त यष्टावस्वासो नरच्छिरोरारहाणाः पुरूणीदस्मो निरीयादिजम् भैराद्रोचते वनः विभावा आदस्य वातो अनोवादिशोतिरस्तुर्न सर्यामसनामनुद्योन् नयम् विपभो नरेषण्यभो गर्भे सन्तम् रेषणारेषयन्ति अन्धाः पश्यानदभन्नभिख्या नित्यासुजीम् प्रेतारो अलक्षन् महस्स राजजेष देपनिर्दन्निनजिनस्य पशूनः पदः उपद्रजम् तमद्राजो विधन्नित् स यो मृडा नराम् नरोदस्योऽस्रवोभिरस्ति जीवपीतसर्गः प्रजस्तस्रानश्रीश्रीतयोनौ आयः पुरम् नार्मिणीमदीदे दत्यः कविर्नभन्यो ओ नार्वा सूरो नरुरुक्वाम् छदात्मा अभिद्विजन्मात्रीरोचनानि विश्वारजांसि सुजानो अस्तात् होतायुजुष्टो अपांसधस्थे अयम् सहोतायोद्विजन्मा विश्वादधे वार्याणि श्रवस्या मर्तो यो अस्मै सुसुको ददास पुरुत्वा दास्वान्वो चेतिरग्ने तपस्विता रोदस्येव शरणामहस्य
व्याधिनस्य धनिनः प्रहोषे चितरारुषः कदाचन प्रजिगतो अदेवयोः स चन्द्रो विप्रमर्त्यो महो प्राधन्तमो दिवि प्रप्रेत्ये अग्ने वनुषस्याम नेत्रम् नयंसिम् यागोषु गव्यवस्वाध्यो विदधे अप्सुजीजनन् अरे जेताम् रोदसीपा च सा गिरात् प्रतिप्रियम् च जनञ्जनुषामवाह यद्धत्यद्वाम्बुरुमीलस्य सोमिनः प्रमित्रासो न दधिरे स्वाभुवाः अधक्रतुम् विदतम् गातुमच्चतभुतश्रुतम् वृषणापस्यावतः आवाम्भूषान् क्षिरयो जन्मलोकस्य प्रवाच्यम् वृषणादक्षसे महे यदि मृता जभगतो यदर्वते प्रोत्र यासिम्यावीतो अध्वरम् प्रसाक्षितिरसुरजामहि प्रजर्तावानाभृतमाघोषतो बृहत् युवम् दिवो गृहतो दक्षमाभुवम् कान्नधुर्युपयुञ्जाते अमः मही अत्र महिना वारमृण्वतो रेणवस्तु च आसद्मन्धेनवाः स्वरम् दितावूपरतादिसूर्यमानिमृता गुषसस्तक्ववीरीव आवामृताय केशिनीरनूषतमित्रयत्रवरुण गातुमर्चतः अभत्मनासृजतम् पिन्वतम् धियो जिवम् विप्रस्य मन्मनाभिरज्यतः यो वाम् यज्ञैः स समानो हतसति कविर्होता यजति मन्मसाधनः उपाहरम् गच्छतो बीतो अध्वरमच्छागिरस्वमलिङ्गम् तमस्मयो युवाम् यज्ञैः प्रथमा गोभीरञ्जतरुतावानामनसो न प्रयुक्तिषु भरम् मन्मना संयता गिरो दृप्यता मनसा रेवता साथे रेवद्वयो ददाथे रेवता साथे नरा मायाभीरितभूतिमाहीनम् वान्द्यावोहभिर्नोत सिन्धवो न देवत्वम् पनजो नानसुर्मघम् युवम् वस्त्राणि बीभसावसाथे युवो रच्छिद्रामन्तवोह सर्गाः अपादिरतमृतानि विश्वऋतेन मित्रावरुणासु चेथे एतश्च नत्वो विचिकेतदेषाम् सत्यो मन्त्रः कविशस्तर्घावान् शिरसिंहन्ति चतुरश्रि रुक्रोधे भरितोः प्रथमाजूर्यन् अपादेति प्रथमा पद्वतीनाम् कस्तद्वाहम् मित्रावरुणाचिकेत गर्भो भारम्भरत्याचीदस्य ऋतम् विभक्तिनृतन्नितारीर् रयन्तमित्परिजानम् कनीनाम् पश्यामसिनोपनिपद्यमानम् अनपप्रज्ञापिततावसानम् प्रियम् मित्रस्य वरुणस्य धाम अनस्वो जातो अनभीसुरर्वाकनिक्रतत्वदयदूर्ध्वसानोः अथैतम् ब्रह्मजुषुर्युवानः प्रमित्रे धाम वरुणे गृणन्ताः आधेनवो मामतेजमवन्तीर्ब्रह्मप्रियम् दीपजान् स्वस्मिन्नूधन् विद्वो भिक्षेत वयुनानि विद्वानासा विवासन्नदीति मुरुष्येत् आवाम् मित्रावरुणा हव्यजुष्टिम् नमसा देवावसावृत्याम् अस्माकम् ब्रह्मपृतनासु दह्या अस्माकम् वृष्टिर्दिव्यासु पारा इदामेवामहसजोषाः हव्येभिर्मित्रावरुणानहोभिः घृतैर्घृतस्नो अधयद्वामस्मे अध्वर्यवो नधीतिभिर्भरन्ति प्रस्तुतिर्बान्धामनप्रयुक्तिरयाः मित्रावरुणासु वृत्तिः हिनक्ति यद्वाम् विदधे होता सुम्नम् वाम् सूरिर्वृषणाभिलक्षणन् दीपाय धेनुरतीतिर्वृताय जनाय मित्रावरुणाः विर्दे
हिनोति यद्वाम् विदधे समर्याम् स रातहम् व्योमानुषो न होता उत वाम् विक्षुमध्यास्पन्धो गावापश्च पीपयन्त देवीः उतो नो अस्य पूर्व्यः पतिर्दन्वीतम् पातम् पयसमुश्रियायाः कृष्णार्णवम् वीर्याणि प्रवोदम् यः पार्थिवानि विभमे रजांसि यो अस्कभाजदुत्तरम् सधस्थम् विचक्रमाणस्त्रेदोरुगायः प्रदर्कृष्णस्तवते वीर्येण मृगो न भीमः कूचरोगीरिष्ठाः यस्योरुषु त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णवे सूषमे तुमन्वगिरिक्षित गुरुगाजाय वृष्णे यजिरम् दीर्घम् प्रजातम् सधस्थमेको विहमे त्रिभिरुत्पदेभिः यस्य त्रिपूर्णामधूना पदान्यक्षीयमाना स्वधया मदन्ति यवत्युधातु पृथिवीमुदद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमपि पातो अस्याम् नरो यत्र देवयवो मदन्ति गुरुक्रमस्य दहि बन्धुरित्था विष्णोः पदे परमे मध्वमुत्साह सा भाम् वास्तोऽन्यश्वसिकमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राहतदूरुगायस्य पृष्ठः परमम् पदमपभाति भूरि प्रभक्पाम् तमन्धसोऽधियाजते महेशूराय विष्णवेदार्चत यासानूनि पर्वतानामताभ्यामहस्तश्चतुरर्वदेव साधुना एषमित्था समरणम् श्रीवतोरिन्द्रा विष्णो सुतपामुष्यति यामत्याय प्रतिधीयमानविकृशानोरस्तु रसनामोरुष्यथाः आयीम् वर्धन्ति मह्यस्य पुंस्यम् विमातरा नयति वेदसे भुजे दधातिपुत्रो परम् परम् पितुर्नाम तृतीयमधीरोचने दिवः तत्तदिकस्य पुंस्यम् गृणीमशीरस्य त्रातुरऋणस्य मीलुषाः यः पार्थिवानि त्रिभिरुद्विगामभिरुक्रमिष्टोरुगायाय जीवसे वेलितस्य क्रमणे स्वदृशो भिक्षायमत्यो भुरण्यति तृतीयवस्य न किरातदर्शति वयश्च न पदयम् तः पदत्रिणाः चतुर्भिः साकम् न बलिम् च नामभिश्चक्रम् न वृत्तम् यदीन्द्रवीविवदे बृहच्छरीरो विविमानरुक्वभिर्युवकुमारप्रत्येत्याहवम् भवा मित्रो न सेव्यो घृतासु तिर्विभूतद्युम्नये भजावु सप्रथाः अधादे विष्णो विदुषा चिदध्यस्तोमो यज्ञश्च राज्यो हविष्मता यः पूर्व्याय वेदसे नवीयसे सुमध्यानये विष्णवेददासरि यो जातमस्य महतो महिब्रवत्से दुःश्रवोभिर्युज्यम् चिदभ्यासत् तमुस्तोतारः पूर्णम् यथा वितरितस्य गर्भम् जनुषा विवर्तन आस्य जानन्तो नाम चिद्विवर्तनमहस्ते विष्णो सुमतिम् भजामहे तमस्य राजावरुणस्तमस्विना कृतम् सचन्तमारुतस्य वेधसाः राधारदक्षमुत्तममहर्विदम् व्रजम् च विष्णस्य जीवाम् अपोर्नुते आयो विवाय सचथा जदैर्यरिन्द्राय विष्णः सुकृते सुकृत्तरः मेधा जन्मस्त्रगधसहार्यमृतस्य भागे यजमानमाभजत् अभोज्जग्निर्ममुदे दिसूर्यो व्यूषाश्चन्द्रा बह्यावो अर्चिषाः आयुक्षातमस्विना जातमेरथम् रासावीद्देवः सविता जगत्पृथक् यद्युञ्जाते वृषणमश्विना रथम् घृतेन नो मधूना क्षत्रमुक्षतनम्
अस्माकम् ब्रह्मपृतनासु जिन्वतम् भजम् धनासूरसाता भजेमहि अर्वाङ्क्रीचक्रो मधुवाहनो रथो जीरास्वो अश्विनोर्यातु सुष्टूतः बन्धुरो मघवा विश्वसौभगः सन्नावक्षद्विपदे चतुष्पदे आनवोर्जम् वहतमश्विना युवम् मधुमत्या नः कसजामि मिक्षतम् राजस्थानिष्ठम् नीरवांसि वृक्षतम् सेधतम् वेदो भवतम् सजाभुवा युवम् गगर्भम् जगदीर्धत्सो युवम् विश्वेषु भुवनेष्वन्तः युवमग्निम् च वृणना भवश्च वनस्पतीङ्गश्विना वैराजेथा युवम् हस्तो भिडजा भेडजेभिरसो हस्तो रथ्या आराच्येभिः अतो क्षत्रमधिधत्त उग्रायो माम् गमिष्मान् मनसा ददास वसुनो अभिवादयमनाः हरि रुद्रापूर्वन्तु बृहन्तादस्यतम् नो वृषणाभविष्टौ दस्राहयद्वेक औषत्यो वाम् प्रयस्तस्राते अगवाभिरूति को वाम् दासस्सु मतयेति तस्यैव सूर्यध्ये नमसा पदे गोः जिगतमस्मे रेवतीः पुरन्धीः कामप्रेणेव मनसाचरन्ता युक्तो हयद्वाम् तौग्र्याय भेरुर्विमध्ये अर्णसोधायि वज्रः उपवामवः शरणम् गमेयम् सूरो राज्ञपदयभिरेवैः उपस्तुतिनौ तथ्यमूरुष्येन्मामाभिमेप तत्रिणी विदुग्धाम् मामे दोदसदयश्चितो धात्प्रियद्वाम् बद्धस्व निगादादिक्षाम् नमागरन्नद्यो मातृतमादासाय दीम् सुसमुग्धमबाधूः शिरो यदस्यत्रैतनो वितक्षः स्वयम् दासगुरो अंसावविग्ध दीर्घतमामामथेजो जुर्वाञ्चशमे युगे अपामर्थम् यदीनाम् ब्रह्मा भवति सारथिः प्रद्यावा यज्ञैः पृथिवीर्ता वृथा महीस्तोणे वितथेन प्रचेतसा देवेभिर्ये देवपुत्रे सुतं सेत्था धिया वार्याणि प्रभूषतः पुरवन्ये पितुरद्रुहो मनो मातुर्महिस्वतपस्तद्धवीमभिः सुरेतसा पितरा भूमचक्रसुरुप्रजाया अमृतम् परीमभिः ते सूनवस्कपासस्तुतम् स सोमही जज्ञर्मातराः पूर्वचित्तये स्थातुश्च सत्यम् जगतश्च धर्माणि पुत्रस्य पाथः पतमद्वाजाविनः ते मालिनो ममिरे सुप्रचेतसो जामीसयोनी मिथुना समोकसा नव्यम् तन्तुमातन्वते दिविसा मुद्रे अन्तः कवयः सुदीतयाः तद्राधो अद्य स विदुर्वरेण्यम् भयम् देवस्य प्रसवेवानामहे अस्मभ्यम् यावा पृथिवी सुचेतुना रजम् दत्तम् वसुमन्तम् सदग्निनम् ते हिद्यावा पृथिवी विश्वसम्भुवऋतावरीरजसोधारयत्कवि सृजन्मानि धिषणे अन्तरीयते देवो देवी धर्मनासूर्यः शुचिः उरव्य च सा महिनी असश्चता पिता माता च भुवनानि रक्षतः श्रीकृष्णमेव पुष्ये येन रोदसी पिता यत्सीमभिरूपैरवासयत् सवर्ण्यः पुत्रः पित्रोः पवित्रवान् पुनातिधीरो भुवनानि मायया धेनुम् च कृष्णम् ऋषभम् सुमेधसम् विश्वाः शुक्रम् वयो अस्य दुक्षत
अयम् देवानामपसामपस्तमोजो जजानरोदसी विश्वसम्भुवा दियो ममेरुजसी सुक्रतूजजाजलेभिस्कम्भरेभिः समाजुजे तेनो गृणाने महिने महिश्रवाः क्षत्रम् जावा पृथिवीदासतो बृहत् येनाभिवृष्टिस्ततनाम विश्वः भरायमोजो अस्मे रविन्वरम् किं श्रेष्ठः किं जविष्ठो न आजगन्तिमीयते दूत्या अङ्कज्यदूतिवा न निन्द्यमजमसंयो महाग्रोग्ने भ्रातर्दृढयद्भूतिमोदिमा एकम् चमसञ्चतुरः कृणोत न तद्वो देवा अब्रुवन्तद्वागमम् सौधन्वनायद्येव करिष्यत साकम् देवैर्यज्ञियासो भविष्यत अग्निम् दूतम् प्रति यदब्रवीतः स्वः कर्त्वो रथ उदेह कर्त्वाः धेनुः कर्त्वा युवसा कर्त्वा द्वाराणि भ्रातरनुवः कृत्येवासि चक्रवाम् सर्ववस्तदा पृच्छतकेन भूत्यस्य दूतो न आजगन् यदा वाक्यश्च मसाम् चतुरः कृतानादित्वष्टाज्ञाः सन्तर्ण्यानये हनामैनाग्निर्त्वष्टादिनब्रवीच्चमसंजेते पपानमनिन्द्रिषु अन्यानामानि कृण्वते सुते सचाम् अन्यैरेणाम् कन्या आनामभिस्फलत् इन्द्रो हरियुजे अस्ति नारदसंबृहस्पतिर्विश्वरूपामुपाजत त्रिपुर्विद्भावाजो देवाङ्गच्छतस्वसो यज्ञम् भागमेतन निश्चर्मणो गामरिणीतधीतिभिर्याचनम् दायुवसातागृणोतन सौधन्वना अश्वदश्वमतक्षतयुक्त्वा रथमुपदेवायातन इदमोदकम् पीबदेत्यब्रवीतनेदम् वाघापिपदामुञ्जने जनम् सौधन्वनायदितन्ने वर्यसतृतीये घासवने मादयाध्वै आपो भूजिष्ठादित्येको अब्रवीदग्निर्भूजिष्ठयित्यन्यो अब्रवीत् वदर्यन्तीम् बहुभ्यः प्रेको अब्रवीदृतावदन्तश्च मसाङ्गविंसत श्रोणामेकाबुधकम् गामवाजति मांसमेकः पिंसति सूनयाभृतम् आयमृजस्य कृतेको अपाहरत्यंसित्पुत्रेभ्यः पितरा उपावतुः उद्वत्स्वस्मागृणोतनातृणम् विवत्स्वस्य पश्यजानरः अगोह्यस्य यदसस्तना गृहे तदद्येतमृभवो नानुगच्छथ सम्मेल्य यद्भुवनावर्यसस्वदत्पस्वित्तात्या पितरा वासतुः असपदयः करस्रम् बाधलेयः प्राब्रवीत्प्रोदस्मा अब्रवीतन सुषुप्वाम् सर्ववस्तदा वृक्षागोह्यकैतन्नो अबूबुधत् स्वानम् वस्तो बोधयितारमब्रवीत् संवत्सरजितमद्याभ्यर्थित दिवायादिमरुतो भूम्याग्निरयम् वातो अन्तरिक्षेण याति अद्भिर्यादिवरुणः समुद्रैर्युष्मान् इच्छन्तः समसो न पातः मानो मित्रो वरुणो अर्यमाजुरिन्द्रर्भुक्षा मरुतः परिख्यन् यद्वाजिनो देवजातस्य सप्ते प्रवक्ष्यामो विदधे वीर्याणि यन्निर्नजालेऽप्नसा प्रावृतस्य दातिम् गृभीताम् मुखतो नयन्ति सुप्राङ्गजो वेम्यद्विश्वरूप इन्द्रापूष्णो प्रियमप्येधिपाथाः एतच्छागः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः अभिप्रियम् यत्पूरो समर्वदास्पृष्टे देनम् सहस्रवसा जिन्वति
यद्भविष्यमृतसो देवयानम् धर्मानुषाः पर्यस्वन्नयन्ति अत्रागोष्ठः प्रथमो भागयेति यज्ञम् देवेभ्यः प्रतिवेदयन् नयः होराध्वर्युरावयाग्निबिन्धोग्रावग्राभपुतम् सासु विप्रः तेन यज्ञेन स्मरम् कृतेन स्पृष्टेन भक्षणा प्रीणध्वम् यूपव्रस्कामुदयेयोपवाहाश्च शानम् ये अश्वयूपाय दक्षति ये चार्वते पचनम् सम्भरम् चितो तेषामभिगोर्तिर्नयिन्वतु उपप्रागात् सुमन्मेधायमन्मदेवानामासा उपवीतपृष्ठः अन्वेनम् विप्राऋषयो मदन्ति देवानाम् पुष्टे च कृमासु बन्धुम् यद्वाजिनो धाम सन्तानमर्वतो यासीर्षण्यारसनारज्जूरस्य यद्वाघास्य प्रभृतमास्ये एतृणम् सर्वाता ते अपि देवेष्वस्तु यदस्वस्य क्रविशो मक्षिका स यद्वास्वरो स्वधीतो रिक्तमस्ति यद्भस्तयोस्वविदुर्यन्नकेषु सर्वाता ते अपि देवेष्वस्तु यदो मध्यमुदरस्य भवाति च आमस्य क्रविशो गन्धो अस्ति सुकृतादच्छ वितारः कृण्वन्तु तमेधम् श्रुतपाकम् पचन्तु यत्ते गात्रादग्निना वच्यमानादभिशूलम् निघतस्यापधावति मातद्भूम्यामाश्रीषन्मातृणेषु देवेभ्यस्तदुसद्भ्यो रातमस्तु ये वाजिनम् परिपश्यन्ति पक्वम् ये माहुस्सुरभिर्निर्हरेति ये चार्वतो मांसभिक्षामुपासतमुतो तेषामभिगोर्तिर्नयिन्वतु यन्नीक्षणम् मांसजन्यामुखाया पात्राणि योष्ण आसेचनानि ऊष्मण्याभिधानाः तरूणामङ्गाः सूनाः परिभूषन्त्यश्वम् निक्रमणम् निषदनम् विवर्तनम् यच्च पद्भिः समर्वतः यच्च पपो यच्च घासिम् जघास सर्वाता ते अपि देवेष्वस्तु माध्वाग्निध्वनयैर्धूमगन्धिर्मोघाभ्राजम् च इष्टम् वीतमभिगोर्तम् वषत्कृतम् तम् देवासः प्रतिगृह्णम् च स्वम् यदस्वायवासमुपसृणम् च धीवासम् जाहिरण्यान्यस्मै सन्दानमर्वन्तम् पड्वीशम् प्रिया देवेष्वायामयन्ति यदिते सा देवहसा सुकृतस्य पाष्ण्याः वाकसजावातुतोद सृजेवता हविषो अध्वरेषु दर्भाता ते ब्रह्मणा सूदयामि चतुस्त्रिंशद्वाजिनो देवबन्धोर्वङ्घ्रीरस्वस्य स्वधीतिः समेति अच्छिद्रागात्रा भजुना ऋणोदपरस्परुरनुभुष्याभिसस्ता एकस्पष्टुरस्पस्याभिसस्ताद्वायन्तारा भवतस्तथा ऋतुः या ते गात्राणामृथुधा गृणोमितादाविन्दानाम् प्रजोहोम्यग्नौ मात्वा तमत्प्रिय आत्मा प्रियन्तम् मा स्वधीतिस्तन्वा आदिष्टिवत्ते माते गद्भुरविसस्तादिगागच्छिद्रागात्राण्यसिनामिथूगः न वावुजेतम् व्रीयसे नरिष्यसि देवाञ्जिलेषु पतिभिः सुखेभिः अधीते युञ्जापृषाति अभूतामुपास्ताद्वाजी धुरिरासभस्य श्रव्यम् नो वाजीश्वस्यम् पुंसः पुत्राम् उत विश्वापुषम् रयिम् अनागास्त्वम् नो अदीतिः कृणोतु क्षत्रम् नो अश्वो वनताम् अभिष्मान् यदक्रन्दः प्रथमम् जायमानबुद्ध्याम् समुद्रादुतमापुरीषात् सेनस्य पक्षः ऋणस्य बाहूपस्तुत्यम् मही जातम् ते अर्वन्
यमेन धत्तम् कृतयेन मायुनगिन्द्रायेनम् प्रथमो अध्यतिष्ठत् गन्धर्वो अस्य रसनाम गृह्णात् सूरादस्वम् वसवो निरादष्ट अधीयमो अस्यादित्यो अर्वन्नसि कृतो गुह्येन व्रतेन असि सोमेन समया विवृक्त आहुस्ते त्रीणि दिविबन्धनानि त्रीणिदाहुर्दिविबन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उदेवमेव रुणश्चान् सर्वम् यत्रादाहुः परमम् जनित्रम् इमा देवाजिन्नवमार्जनानि मा सभानाम् समितम् विधाना अत्रा ते भद्रारसना पश्य मृतस्य अभिरक्षन्ति गोपाः आत्मानम् ते मनसा रातजानामवो दिवा पतयन्तम् पतङ्गम् शिरो अपश्यम् पथिभिः सुखेभिररेणुभिर्जेहमानम् पतत्री अत्रा ते रूपमुत्तममपश्यन्त्रीषमानमिषापदे गोः यदा देवत्तो अनुभोगमानलादिग्रशिक्षपोषधीरजीवः अनत्वारथो अनुवर्यो अन्वन्ननुगावो नभगः कनीनाम् अनुव्राता सस्तव सख्यमी युरनो देवाममिरे बीर्यन्ते हिरण्यशृङ्गो यो अस्य पादामनो जवावरजिन्द्र आसीत् देवाजितस्य विरज्यमाजन्यो अर्वन्तम् प्रथमो अध्यतिष्ठत् ईर्मान्तासस्सिनीकमध्यमासः संसूरनासो दिव्यासो अत्याः हंसाजीवश्रेणिसो यतम् ते यदाक्षेषुर्दिव्यमज्ममस्वाः तव शरीरम् वद जिष्वर्वन्तव चित्तम् वाताजि भद्रजीमान् तव शृङ्गानि विष्ठीता पुरुत्रारण्येषु जर्भूराणाचरन्ति उपप्रागाच्छसनम् वाज्यर्वादे भद्री चामनसादीध्यानः अजः पुरोणीयते नाभीरस्यानुपश्चात् कवयो यन्ति रेभाः उपप्रागात् परमम् यत्सदस्तमर्वाच्चापितरम् मातरम् च अद्या देवान् जुष्टतमोहि गम्यासास्ते दाजुषे भार्याणि अस्य वामस्य पलितस्य होतस्तस्य भ्राता मध्यमो अस्य स्नाः तृतीयो भ्राता घृतपृष्टो अस्यात्रापस्यम् विस्पतिम् सप्तपुत्रम् सप्तयुञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनामा तृणाभिचक्रमचरमनर्वम् यत्रेमा विश्वाभुवनाधितस्तुः इमाम् रथमधिजे सप्ततस्तः सप्तचक्रम् सप्तवहन्त्यस्माः सप्तस्वसारो अभिसन्नवन्ते यत्र गवाम् निहिता सप्तनाम ओददविष प्रथमम् जायमानमस्तन्वन्तम् यदनस्ता बिभर्ति भूम्यासुरसृगात्मा क्वस्मित्वो विद्वाम् समुपगात् प्रष्टुमेतत् आकः पृच्छामि मनसा वीजानम् देवानामेनानिहिता पदानि वत्से भष्कयेभिः सप्ततन्तोन्वितत्मिरे कवयभो तवाहु अधीविद्वान् चिकिदुषस्ति तत्र कवीन् पृच्छामि विद्मनेन विद्वान् विजस्तस्थम् भरणिपालजाम् सिजस्य रूपे किमपि स्विदेकम् इगब्रवीद्विजयी मङ्गवेदास्य वामस्य निहितम् पदम् वेः शीर्ष्णः क्षीरम् दुह्रते गावो अस्य बभ्रिम् वसानावुदकम् पदाभूः माता पितरमृता प्रभाजधीर्जग्रे मनसा संविजग्मे साभीभत्सर्गर्भरसानि विद्धानमस्वन्तजिदूपवाकमीयुः युक्ता मातासीद्धुरिदक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः अमीमे द्वत्सो अनुगाम पश्यद्विश्वरूप्यम् त्रिषु योजनेषु
तिस्रो मातृस्त्रीन् पितॄन् बिभ्रते कूर्ध्वस्तस्थौमेमवग्लापयन्ति मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वविदम् वाचमविश्वमिन्वाम् द्वादशानम् नहि तज्जराजवर्वर्ति चक्रम् परिज्यामृतस्य आपुत्रा अग्ने मिथुनासो अत्र सप्तशतानि विंशतिश्च तस्सुः पञ्चपादम् पितरम् द्वादशाकृतिम् दिवाहुः परे अर्धे पुरीषिणम् अचेवे अन्य उपरे विदक्षणम् सप्तचक्रेशलराहुरर्पितम् पञ्चारे चक्रे परिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वाः तस्य नाक्षस्तप्यते भूरि भारस्वनादेवनसीर्यते सनाभिः सनेऽपि चक्रमजरम् विवावृतमुत्तानायाम् दशयुक्ता वहन्ति सूर्यस्य चक्षुरजसैत्यावृतम् तस्मिन्नार्पिता भुवनानि विश्वाः साकञ्जानाम् सप्तशमाहुरेकजम् षडिज्यमारिषयो देवजाजिति एषामिष्टानि विहितानि धामसस्थात्रेणेजन्ते विकृतानि रूपसः स्त्रियः सतीस्ताम् ओमे पुंसाहुः पश्य दक्षन्नान्न विचेददन्धः रवैर्यः पुत्रः स यीमाचिकेतयस्तावीजानात् स पितुष्पिता सत् अवः परेण परयेणावरेण पदा वत्सम् बिभ्रति गौरुदस्तात् सा कद्रीचीकाम् स्विदर्धम् परागात्मस्वित्सूतेन हि यूथे अन्तः अवः परेण पितरम् यो अस्यानुवेद परयेणावरेण कवीयमानः कलिह प्रवोचद्देवम् मनः कुतो अधिप्रजातम् ये अर्वाञ्चस्ताम् उपराजाहुर्ये पराञ्चस्ताम् अर्वाच आहुः इन्द्रश्च यागक्रतः सोमतानि धुरानयुक्ता रजसो वहन्ति द्वासु पर्णा सयुजा सखा जासमानम् वृक्षम् परीषस्व जाते तयोरन्यः पित्वलम् स्वाध्वत्तरस्वन्नन्यो अभिजागसीति यत्रासु पर्णा अमृतस्य भागमनिवेशम् विदधा विस्वरन्ति इलो विश्वस्य भुवनस्य गोपाः समाधिरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वतः पर्णानि विशन्ते सुपते चाधिविश्वे तस्येदाहुः पिप्पलम् स्वाद्वग्रे तन्नोन्न सद्यः पितरम् न वेद यद्गायत्रे अधिगायत्र माहीतम् त्रैष्टुभाद्वात्रैष्टुभन्निरदक्षत यद्वाजगज्जगत्याहीतम् पदम् ययुक्तद्विदुस्ते अमृतत्वमानसुः गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टुभेन वाकम् वाकेन भागम् द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः जगता सिन्धुम् दिव्यस्तभाजद्रथम् तरे सूर्यम् पर्यपश्यत् गायत्रस्य समिधस्तिस्राभुस्ततो बह्ना प्ररीरिते महित्वा उपक्वये सुदुधाम् धेनुमेताम् सुभस्तो गोधुकुततो हदेनाम् श्रेष्ठम् समम् स वितासा विषन्नोभिद्धो घर्मस्तदृषु प्रवोचम् हिङ्कृण्वतीव सुपत्नीव सूनाम् वत्समिच्छन्ति मनसाभ्यागात् दुरामश्विभ्याम् वयो अग्नेयम् सावर्धताम् महते सौभागाय गौरमी वेदनु वत्सम् विशन्तम् मूर्ध्वानम् हिङ्गकृणोन्मातबाहु श्रुत्वानम् घर्ममभिवावसानामिमातिमायुम् प्रजते पयोभिः अयम् सतिम् तेजेन गौरभीवृतामिमातिमायुम् धसनावधिश्रिता साधित्यभिर्निः चकारमत्यम् विद्युद्भवन्ती प्रतिवौरिमौहत अनच्छाये दुरगातु जीवमेजध्रुवम् मध्यापस्यानाम्
जीवो मृतस्य चरति स्वधाभिरमत्यो मत्येः नासयोनिः अपश्यम् गोपामनीपद्यमानमा च पराः च पतिभिः सरन्तम् सध्रीजीर्वसानावारीमत्तिभुवानेष्वन्तः ययीम् चकारणसो अस्य वेदययीम् ददर्शहिर्हिन्नु तस्मात् समादर्यो नापरीवीतो अन्तर्बाहु प्रजानिर्वेदिमाविवेश यौर्मे पिता च नितानाभिरत्र बन्धुम् मे माता पृथिवी महीयम् उत्तानयोस्तम्भो ओर्योनिरन्तरत्रा पिता दोहितर्गर्भमाधात् पृच्छामि त्वा परमन्तम् पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य नेतः पृच्छामि वाचः परमम् व्योम इयम् वेदिः परो अन्तः पृथिव्या अयम् यज्ञो भुवनस्य नाभिः अयम् सोमो वृष्णो अश्वस्य नेतो ब्रह्मायम् वाचः परमम् व्योम सप्तार्धगर्भा भुवनस्य नेतो विष्णोस्तिष्ठन्ति प्रतिशा विधर्मणि ते धीतिभिर्मनसा देवी पश्चितः परिभुवः परिभवन्ति विस्मताः न विजानामि यदि भेदमस्मिन्यः सन्नद्धो मनसा चरामि यदामागम् प्रथमजा ऋतस्यादिद्वाचो अश्नुवे भागमस्याः अपाङ्गेति स्वधया गृभीतो मत्यो मत्येः नासयोनिः तास्वम् दाविषूचीनाः विजन्तान्या अन्यम् चैक्यर्नरिचैक्युरन्यम् ऋचो अक्षरे परमे व्यो मन्यस्मिन् देवाधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति यत्तद्विदुस्त इमे समासते सूर्यवसाद्भगवतीः भूया अथो वयम् भगवन्तः स्याम अद्भिर्णमग्ने विश्वदानीम् पिबसुद्धमोपरमाचरन्ति गौरीर्मे वाञ्जसलिलानि दक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् तस्याः समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रतिशश्चतस्रः ततः अक्षरत्यक्षरम् तद्विश्वमुपजीवति शकमयम् धूममारादपस्यम् विषुवता परजेनावरेण उक्षाणम् कृष्णीमभजन्त वीरास्तानि धर्माणि प्रथमान्यासन् प्रयः केचिन ऋतुधा विदक्षते संवत्सरेव पतयेकयेषाम् विश्वमेको अभिदष्टे सचीभिर्ध्रादिरेकस्य ददृशेन रूपम् चत्वारिवात्परिमिता पदानितानि विदुर्ब्राह्मणायेव भीषिणाः गुहात्रीनि निहितारेऽङ्गयन्ति तुरीयम् वाचो मानुष्या वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाधुरथो दिव्यस्व सुपर्णो गरुत्मान् एकम् सद्विप्रा बहुधा वदन्त्यग्निम् जमम् मातरिष्वानमाहुः